जगत धामाग्रिधः कस्य सविद्धनम् कुर्वन्नेवेह कर्म निजिजीविखेच्छत कांस्ते प्रयत्याभिषत तद्धावतोऽन्यानत्येति तिष्ठोम कर्षवा दधाति तदेजति तन्नैजति तद्धूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदो सर्वस्य वाज्जतः जस्तु सर्वाणि भूतान्यात्मन्नेव नोपश्यति सर्वभूते खोजात्मानन्ततो न विचिकित्सति जसमेन सर्वाणि भूतान्यात्मैव भूतबीजानतः तत्र को मोहः कः शोक कतवा मनोपश्यतः सपर्जगाच्छुकरमकायामभ्रणमसना वीरघ्नो शुद्धमपापविद्धम् कवेरं मनीखि क्षीरे सम्भूतेञ्जभिनाशाञ्जाजस्तदवेदो भयघ्नो सह विद्यायामरेतामशनुते वायुरनिलममृतमथेदं भसमान्तघ्नो विस्मरा कृतघ्नुसमरा अग्नेन यशोपथाराये असमान्नविषवानिधे वभ्भयोनानभ्यदात्तरेण सत्यस्यापेता मोघम् जोसावादित्ये पुरुषः सोऽसावहम् ॐ माघं ब्रह्मा जज्जाग्रतो जाग्रतो जति यज्जाग्रतः जाग्रतो दूरान् दूरान् जाग्रतो जाग्रतो दूरम् दूरमुदैति उदैति दूरान् दूरमुदैति उदैति दैवं दैवमुदैति उदैति दैवम् उदैतीत्युत ऐति दैवं तत्तद्दैवं दैवं तत् तदो सुप्तस्य सुप्तस्य तत्तदो सुप्तस्य ओ इति यो सुप्तस्य तथा तथा सुप्तस्य सुप्तस्य तथा तथैवैव तथा तथैव एवैत्येत्येवैव